धर्मसंग्रह नमो रत्नत्रयाय नमो रत्नत्रयाः रत्नत्रयं नमस्कृत्य सर्वहितोदयं कथ्यते मोहनाशाय धर्मसारसमुच्चयः तत्र प्रथमं तावत् त्रीणि रत्नानि तथ्यदा बुद्धो धर्मः संघश्चेति त्रीणि यानानि तद्यथा श्रावकयानं प्रत्यक्बुद्धयानं महायानं चेति पंचबुद्धः तद्यथा वैरोचनः अक्षोभ्यः रत्नसंभवः अमिताभः अमोघसिद्धिश्चेति चतस्रो देव्यः तद्यथा रोचनी मामकी पाण्डुरातारा चेति पंचरक्षा तद्यथा प्रतिसरा सहस्रप्रमर्दनी मारीची मंत्रानुसारिणी शीलवती चेति सप्त तथागताः तद्यथा विपश्यी शीखी विश्वभुः क्रकुच्छन्दः कनकमुनिः काश्यपः शाक्यमुनिश्चेति चत्वारो लोकपालाः तद्यथा धृतराष्ट्रः विरूपाक्षः विरूढकः कुबेरश्चेति अष्टौ लोकपालाः तद्यथा इन्द्रः यमः वरुणः कुबेरः ईशानः अग्निः नैऋत्र वायुरिति दश लोकपालाः अष्टलोकपाला अधिक मूर्ध्वः बः ब्रह्मा अधकृष्णः दश लोकपालाः अष्टलोकपाला अधिकमूर्ध्वम् मूर्ध्वम् ब्रह्मा अधः कृष्णः चतुर्दश लोकपालाः तद्यथा दशलोकपालसकलम्
चन्द्रः चन्द्रः सूर्यः सूर्यः पृथ्वी पृथ्वी असुरः असुरः दशक्रोधः क्रोधः तद्यथा तद्यथा यमान्तकः यमान्तकः प्रज्ञान्तकः प्रज्ञान्तकः पद्मान्तकः पद्मान्तकः विघ्नान्तकः विघ्नान्तकः अचरटर्किराजः अचरटर्किराजः नीलदण्डः नीलदण्डः महाबलः महाबलः उष्णिषः उष्णिषः चक्रवर्ती चक्रवर्ती सम्भराजश्चेति सम्भराजश्चेति अष्टौ बोधिसत्त्वाः अष्टौ बोधिसत्त्वाः तद्यथा तद्यथा मैत्रेय्यः मैत्रेयः गगनगञ्जः गगनगञ्जः समन्तभद्रः समन्तभद्रः वज्रपाणिः वज्रपाणिः मञ्जुश्रीः मञ्जुश्रीः सर्वनिवरणविष्कम्भी सर्वनिवरणविष्कम्भी क्षितिगर्भः क्षितिगर्भः खगर्भश्चेति खगर्भश्चेति षड्योगिन्यः षड्योगिनः तद्यथा तद्यथा वज्रवाराहि वज्रवाराहि यामिनी यामिनी सञ्चारणी सञ्चारिणी सन्त्रासनी सन्त्रासनी चाण्डिका चेति चाण्डिका चेति सप्तविधा अनुत्तरपूजा सप्तविधा अनुत्तरपूजा तद्यथा तद्यथा वन्दना वन्दना पूजना पूजना पापदेशना पापदेशन अनुमोदना अधुमोनन अध्येशना अध्यशना बोधिचित्तोत्पादः बोधिचित्तुत्पादः परिणामना चेति परिणामना चेति त्रीणि कुशलमूलानि त्रीणि कुशलमूलानि बोधिचित्तोत्पादः बोधिचित्तोत्पादः आशयविशुद्धिः आशयविशुद्धिः अहङ्कारममपार अहङ्कार ममकार परित्यागश्चेति परित्यागश्चेति